प्रिय दोस्तों, शनिवार का दिन भगवान शनिदेव को समर्पित होता है। दोस्तों, आज हम बात करने वाले हैं शनि मंत्र के बारे में, जो कि बहुत पावरफुल मंत्र है। दोस्तों, अगर आप भी जीवन में बार बार रुकावट, कर्ज, बीमारी, शनि दोष, 7.5, ढैया, नौकरी की समस्या, व्यापार में नुकसान या धन की कमी से परेशान रहते हैं, तो आज का यह शनि मंत्र आपके लिए अत्यंत ही फलदायी माना गया है। दोस्तों, आज के इस वीडियो में हम शनिदेव, शनि मंत्र, शनि बीज मंत्र यानी कि शनिवार स्पेशल और गायत्री मंत्र, शनि दोष निवारण, 7.5 उपाय, ठैया से राहत, धन प्राप्ति मंत्र, कर्ज मुक्ति मंत्र, सुरक्षा और शनिदेव की कृपा के बारे में जानेंगे। दोस्तों, सबसे पहले श्रद्धा से भगवान श्री शनिदेव का स्मरण जरूर करें और उनका मंत्र का उच्चारण भी करना है। मंत्र का उच्चारण दोस्तों हम वीडियो के एंड में करने वाले हैं। उससे पहले हम बात करने वाले हैं शनि भगवान के बारे में। तो दोस्तों, ये सबसे प्रसिद्ध शनि बीज मंत्र है। मान्यता है कि इसका नियमित जाप से एकाग्र करने से शनिदेव की आराधना से सहायक माना जाता है। शनिवार के दिन सुबह स्नान करके पीपल के वृक्ष के नीचे या शनि के मंदिर में सरसों के तेल का दीपक जलाकर इस मंत्र का 108 बार जप करें। पूरी श्रद्धा, संयम और अच्छे कर्म के साथ की गई उपासना विशेष महत्व बताया जाता है। दोस्तों, यदि आप शनि महादशा, 7.5, शनि ढैया, शनि दोष, राहु केतु के प्रभाव, कर्ज, आर्थिक परेशानी, नौकरी में बाधा, व्यापार में नुकसान, कोर्ट कचहरी, मानसिक तनाव या जीवन की कठिनाइयों से जूझ रहे हैं, तो शनिदेव की भक्ति आपको धैर्य, अनुशासन और एक अच्छी प्रेरणा देती है। ध्यान रखें, केवल मंत्र नहीं दोस्तों, बल्कि सत्य बोलना, ईमानदारी, गरीबों की सहायता, बुजुर्गों का सम्मान, पशु पक्षियों की सेवा, कर्म और शुद्धता शनिदेव की आराधना का सबसे महत्वपूर्ण एक हिस्सा माना जाता है। क्योंकि शनिदेव भगवान कर्म के फलदाता हैं, इसलिए सबसे पहले वो आपके अच्छे कर्म को ही देखते हैं। तो दोस्तों, कभी भी किसी का दिल नहीं दुखाना चाहिए और आपको हमेशा सच्ची श्रद्धा भक्ति से हमेशा सामने वाले का मान सम्मान करना चाहिए। तो दोस्तों, आज इस मंत्र का निरंतर जप करने समय शनिदेव की प्रार्थना करें कि हे शनिदेव, हमारे जीवन में जो बुरी है सोच विचार उसे दूर करें और हमें सही मार्ग पर चलने की शक्ति दें, धैर्य दें और शुभ कर्म करने की प्रेरणा दें। दोस्तों, अगर आप शनिवार इस शनि मंत्र और शनि भजन बीज मंत्र, शनि गायत्री मंत्र, शनि दोष निवारण मंत्र, धन मंत्र, कर्ज मुक्ति मंत्र, शनि आराधना और श्रद्धा से सुनते हैं और जपते हैं, तो आपकी भक्ति, आत्मविश्वास निरंतर मजबूत होता है। आप सभी पर शनिदेव की कृपा बनी रहे। दोस्तों, अगर आप चाहते हैं कि आपके जीवन में ढेरों खुशियां आएँ, तो आप शनि मंत्र का जाप 108 बार जरूर करें, जिससे कि शनिदेव भगवान की कृपा आप पर जरूर बरसने वाली है। दोस्तों, इस मंत्र को 108 बार पूरा जाप करना है और अगर आप लगातार 40 दिन जप करते हैं, सुनते हैं इस मंत्र को, तो दोस्तों आपकी हर समस्या का समाधान भगवान शनिदेव खुद करेंगे, क्योंकि उनको उनके मंत्र बहुत प्रिय हैं। तो सबसे पहले उनको प्रसन्न करने के लिए उनका मंत्रों का जाप करेंगे। अगर हम जाप करने में असमर्थ हैं, नहीं कर सकते, हमें टाइम नहीं है, तो दोस्तों आपको बिल्कुल भी चिंता करने की ज़रूरत नहीं है, क्योंकि आप इस वीडियो के माध्यम से फ़ोन पे इस वीडियो को चलाकर पूरा 108 बार जरूर सुने सुबह और शाम, और आप देखेंगे सच्ची श्रद्धा से किया हुआ काम जरूर पूर्ण होता है। तो आप भी अगर सच्चे मन से इस वीडियो को दिल से लाइक करेंगे और हमारे चैनल ज्ञान के साथ सब्सक्राइब करेंगे और कमेंट बॉक्स में जय शनिदेव लिखेंगे तो आपकी मनोकामना जरूर पूरी होगी। दोस्तों, भगवान शनिदेव है ना, कर्म के फलदाता है। अगर आप अच्छे कर्म करते हैं तो किसी से डरने की कोई ज़रूरत नहीं, क्योंकि भगवान आपके कर्म, अच्छी सोच, आपकी सब चीज़ देखते हैं और आपके कर्मों का लेखा जोखा सबसे पहले शनिदेव भगवान ही उनका उसको फल प्राप्त करते हैं। तो दोस्तों, उम्मीद करती हूँ ये वीडियो आपको बहुत पसंद आई होगी। तो पसंद आई तो नीचे एक हाइप का बटन शो कर रहा है, आप उसे ज़रूर दबाएं और शेयर ज़रूर करना सभी लोगों को, ताकि सभी लोगों के जीवन में ढेरों खुशियाँ आएँ और आप सभी का प्यार बना रहे। तो दोस्तों, हमारी यूट्यूब फैमिली बहुत बड़ी जल्द हो जाएगी। तो चलिए दोस्तों, मंत्र शुरू करते हैं। मंत्र हमारा इस प्रकार है। नीलांजन समाभास रविपुत्री यमाग्रजं छायामातण्डसम्भूते तेन मामि शनिश्चरम्। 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 नीलांजन समाभास रविपुत्री यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। नीलाञ्जन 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 समाभास रविपुत्री यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। नीलाञ्जन समाभास रविपुत्री यमाग्रजं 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 छायामातण्डसम्भूते ते नमामि शनिश्चरम्। नीलाञ्जन समाभास रविपुत्रीयमाग्रजं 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 छायामातण्डसम्भूते ते नमामि शनिश्चरम्। नीलाञ्जन समाभास।